श्री शैलपुत्री मंगल स्तोत्रम। यह विशेष स्तोत्र माँ शैलपुत्री को समर्पित है, जो नवरात्रि की प्रथम देवी हैं। मान्यता है कि नवरात्रि के पहले दिन इस स्तोत्र को 7 बार सुनने मात्र से ही जीवन में सभी प्रकार का मंगल आता है और माँ शैलपुत्री की असीम कृपा प्राप्त होती है। यह स्तोत्र आपके जीवन में सुख, आरोग्य और निर्भयता प्रदान करने वाला है। श्री शैलपुत्री मंगल स्तोत्रम। नमस्ते शैलपुत्री त्वं आदिशक्ति स्वरूपिणी, मंगलम देहि मे मातः नवदुर्गे नमोस्तुते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां, सर्वदा रक्ष मां मातः मंगलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः, कामरूपिणि कल्याणी मंगलं देहि सर्वदा। चंद्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां, भक्तिगम्ये शुभे नित्यं मंगलं देहि मे सदा। प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी, सर्वथा रक्ष मां देवी मंगलं देहि सर्वतः। दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे, जीवनं मे सदा सौख्यं मंगलं देहि शैलजे। विपदां नाशिका नित्यं शत्रूणां भयदायिनी, निर्भयं कुरु मे चेतः मंगलं देहि मे अम्बा। शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः, लभते सर्वदा सौख्यं मंगलं तस्य जायते। नमस्ते शैलपुत्री त्वं आदिशक्ति स्वरूपिणी, मंगलं देहि मे मातः नवदुर्गे नमोस्तुते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां, सर्वदा रक्ष मां मातः मंगलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः, कामरूपिणि कल्याणी मंगलं देहि सर्वदा। चंद्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां, भक्तिगम्ये शुभे नित्यं मंगलं देहि मे सदा। प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी, सर्वथा रक्ष मां देवी मंगलं देहि सर्वतः। दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे, जीवनं मे सदा सौख्यं मंगलं देहि शैलजे। विपदां नाशिका नित्यं शत्रूणां भयदायिनी, निर्भयं कुरु मे चेतः मंगलं देहि मे अम्बा। शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः, लभते सर्वदा सौख्यं मंगलं तस्य जायते। नमस्ते शैलपुत्री त्वं आदिशक्ति स्वरूपिणी, मंगलं देहि मे मातः नवदुर्गे नमोस्तुते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां, सर्वदा रक्ष मां मातः मंगलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः, कामरूपिणि कल्याणी मंगलं देहि सर्वदा। चंद्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां, भक्तिगम्ये शुभे नित्यं
मङ्गलं देहि मे सदा। प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी। सर्वथा रक्ष मां देवी मङ्गलं देहि सर्वतः। दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे। जीवनं मे सदा सौख्यं मङ्गलं देहि शैलजे। विपदां नाशिका नित्यं शत्रूणां भयदायिनी। निर्भयं कुरु मे चेतः मङ्गलं देहि मे अम्बा। शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः लभते सर्वदा सौख्यं मङ्गलं तस्य जायते। नमस्ते शैलपुत्री त्वम् आदिशक्तिस्वरूपिणी। मङ्गलं देहि मे मातः नवदुर्गे नमोऽस्तु ते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां सर्वदा रक्ष मां मातः मङ्गलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः। कामरूपिणि कल्याणी मङ्गलं देहि सर्वदा। चन्द्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां भक्तिगम्ये शुभे नित्यं मङ्गलं देहि मे सदा। प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी। सर्वथा रक्ष मां देवी मङ्गलं देहि सर्वतः। दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे। जीवनं मे सदा सौख्यं मङ्गलं देहि शैलजे। विपदां नाशिका नित्यं शत्रूणां भयदायिनी। निर्भयं कुरु मे चेतः मङ्गलं देहि मे अम्बा। शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः लभते सर्वदा सौख्यं मङ्गलं तस्य जायते। नमस्ते शैलपुत्री त्वम् आदिशक्तिस्वरूपिणी। मङ्गलं देहि मे मातः नवदुर्गे नमोऽस्तु ते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां सर्वदा रक्ष मां मातः मङ्गलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः। कामरूपिणि कल्याणी मङ्गलं देहि सर्वदा। चन्द्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां भक्तिगम्ये शुभे नित्यं मङ्गलं देहि मे सदा। प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी। सर्वथा रक्ष मां देवी मङ्गलं देहि सर्वतः। दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे। जीवनं मे सदा सौख्यं मङ्गलं देहि शैलजे। विपदां नाशिका नित्यं शत्रूणां भयदायिनी। निर्भयं कुरु मे चेतः मङ्गलं देहि मे अम्बा। शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः लभते सर्वदा सौख्यं मङ्गलं तस्य जायते। नमस्ते शैलपुत्री त्वम् आदिशक्तिस्वरूपिणी। मङ्गलं देहि मे मातः नवदुर्गे नमोऽस्तु ते। हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां सर्वदा रक्ष मां मातः मङ्गलं देहि मे शिवे। शूलपाणिं सदा धस्से पापं हरति दूरतः। कामरूपिणि कल्याणी
मङ्गलं देहि सर्वदा चन्द्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां भक्तिगम्ये शुभे नित्यं मङ्गलं देहि मे सदा प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी सर्वथा रक्ष मां देवी मङ्गलं देहि सर्वतः दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे जीवनं मे सदा सौख्यं मङ्गलं देहि शैलजे विपदां नाशिका नित्यं शत्रूणां भयदायिनी निर्भयं कुरु मे चेतः मङ्गलं देहि मे अम्बा शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः लभते सर्वदा सौख्यं मङ्गलं तस्य जायते नमस्ते शैलपुत्री त्वम् आदिशक्तिस्वरूपिणी मङ्गलं देहि मे मातः नवदुर्गे नमोऽस्तु ते हिमाद्रिजां महादेवीं वृषारूढां शुभप्रदां सर्वदा रक्ष मां मातः मङ्गलं देहि मे शिवे शूलपाणिं सदा धस्ये पापं हरति दूरतः कामरूपिणि कल्याणी मङ्गलं देहि सर्वदा चन्द्रार्धकृतशेखरां ज्योतिरूपाम्बरप्रदां भक्तिगम्ये शुभे नित्यं मङ्गलं देहि मे सदा प्रथमं रूपमाद्यं त्वं दुर्गायाः शुभदायिनी सर्वथा रक्ष मां देवी मङ्गलं देहि सर्वतः दारिद्र्यं दुःखशमनी आरोग्यं च प्रयच्छ मे जीवनं मे सदा सौख्यं मङ्गलं देहि शैलजे विपदां नाशिका नित्यं शत्रूणां भयदायिनी निर्भयं कुरु मे चेतः मङ्गलं देहि मे अम्बा शैलपुत्रीमिदं स्तोत्रं यः पठेत् श्रद्धया नरः लभते सर्वदा सौख्यं मङ्गलं तस्य जायते श्रीशैलपुत्री मङ्गलस्तोत्रं श्रीशैलपुत्र्यार्पणमस्तु।